श्रीगणेशाय नमः। समस्तदोषशोषणं स्वभक्तचित्ततोषणं निजाश्रितप्रपौषणं यतीश्वर्याग्र्यभूषणं त्रयीशिरोविभूषणं प्रदर्शितार्थदूषणं भजे त्रिजं गतैषणं विभुं विभूतिभूषणम्। समस्तलोककारणं समस्तजीवधारणं समस्तदुष्टमारणं कुबुद्धिशक्तिजारणं भजद्भयाद्रिदारणं भजत्कुकर्मवारणं हरिं स्वभक्ततारणं नमामि साधुचारणम्। नमाम्यहं मुदास्पदं निवारिताखिलापदं समस्तदुःखतापदं मुनीन्द्रवन्द्यते पदम्। यदञ्चितान्तरामदं विहाय नित्यसम्मदं प्रयान्ति नैव येभिदं मुहुर्भजन्ति चाविदम्। प्रसीद सर्वचेतने प्रसीद बुद्धिचेतने स्वभक्तहृन्निकेतने सदाम्ब दुःखशातने। त्वमेव मे प्रसूर्मता त्वमेव मे प्रभो पिता त्वमेव मेऽखिले हितार्थदोऽखिला कतो विता। इति श्रीवासुदेवानन्दसरस्वती विरचितं श्रीदत्तप्रार्थनास्तोत्रं सम्पूर्णम्।